गणेश पुराणम उपासना खंड षड्विंशोध्याय दक्षस्य राज्य प्राप्ति वंश विस्तारश्च। विश्वामित्र उवाच, एकस्मिन् दिवसे शुभग्रहयुते लग्ने शुभे वासरे योगे चारुफले जने च नगरे नानाविधे मेलिते मालां रत्नमयीं ददौ नरपते राज्ञी करेणोकरे सम्प्रार्थ्य द्विरथं कुरुष्व नृपतिं लोकेषु यस्ते मतः तामाज्ञां प्रतिगृह्य वारणपतिः संरञ्जितो धातुभिर्बभ्राम द्विजबन्दिचारणगणैराशासित सर्वतः नानावाद्यकरैर्वृतो नृपभटैर्राज्यार्तिभिः पूरुषैः जिघ्रन् सर्वजनं सभा परिगतं यातो बहिः पत्तनात् नार्यस्तन्नगरे शिशो नतपतीन् कृत्वा पुरो वस्तितान् सज्यार्थं विविधा नराश्च बहुधा श्रेणीमुखाश्च स्थिताः ते सर्वे विमनस्कतां परिगताः स्वं स्वं गृहं चागता या तेऽस्मिन् गहने करिण्यत पुरा यात बहिश्चापरे गजस्य यात कमलासुतं तं संपूजयन् तं द्विरदाननं तं दृष्ट्वैव तस्मिन् निदधे समालां पश्यत्सु लोकेषु सुरेषु नाके वस्त्राणि माल्याणि च भूषणानि दक्षाय दत्तानि तदैव लोकैः ज्ञात्वा मतं पौरजनस्य राजा राज्ञ प्रकृत्योरुभयोस्तदैव ववन्धुर्वाद्यसङ्घाश्च दिव्या भौमा अनेकशः मुमोचो पुष्पवर्षं ते देवाहर्षयुताशुभम् उपविष्टास्तदा लोका यथास्थानं यथाक्रमं नेमुश्च तं दक्षनृपमम् आत्यद्वय संयुतं ताम्बूलानि च वस्त्राणि जनेभ्य प्रदधौ नृपः ब्राह्मणान् पूजयित्वैव दत्त्वा दानान्यनेकशः सम्पूज्य मातरे तां तु वस्त्रालङ्कारणादिभिः दापयामास दानानि ब्राह्मणेभ्यो यथाविधि नरयाने समारोप्य स्वयमारोरुहे गजम् अलङ्कृतं सिक्तमार्गं पताकाध्वज संयुतम् अश्वारूढावमात्यौतौ पुरस्कृत्य ययौ पुरं स्तुवन्ते बन्धिनपौरा नृत्यन्त्यप्सरसपुरः गन्धर्वा गाननिष्णाता धावित्वा यान्त्यमुं पुरः जयशब्दैर्नमः शब्दा वाद्यशब्दो गमद्दिवं नृपद्वारं समासाद्य नत्वा केचित् गृहं ययुः सभायां विवेशो सर्वे सङ्ख्यातीता नृपास्तदा नृयाणां प्रेषयामास मुद्गलाय महामतिः छत्रं ध्वजं चामरं च सुमन्तं प्रकृतिं तत
आयान्तम् उद्गलम् दृष्ट्वा स्वासनात् पुरतो ययो सक्किरीटेन शिरसा पादयो प्रणनामतम् न्यवेशयत् स्वासनेतम् तेनाज्ञप्तोऽन्य आसने उपविष्टो राजसङ्घैः पूजयामास तं मुनिम् गां चापि प्रददौ तत्र ब्राह्मणाय महामतिः उवाच तं नृपो दक्षो भूमुद्गल महामुने अद्यते महिमा ज्ञातो लोकैरेत्तैर्महानयम् शरीरे चारुतराज्य प्राप्तिश्च त्वत्प्रसादतः क्वस्सावस्था पूर्वतनोः कीदृगराज्यं महामुने क्वस्सावस्था पूर्वतनोः क्वेदृगराज्यं महामुने विनायकमहं जाने त्वमेव मुनिसत्तम पुनर्मे मस्तके ब्रह्मन् निधेहि करपङ्कजम् येनाहं सर्वकामानां भजनं स्याच्छिरं मुने विश्वामित्र उवाच आकर्ण्य वचने तस्य मुद्गलोऽथ ब्रवीचतम् न ते भयं रिपुकृतं भविष्यति कदाचन यं यं कामयसे कामं सर्वतस्ते भविष्यति ततस्तस्मै ददो ग्रामान् वासोरत्नधनादिकम् अन्येषां ब्राह्मणानां च गोधनान् यं शोकानि च आशीर्भिरभिनन्द्याथ ययुस्ते ब्राह्मणा गृहम् अमात्याभ्यां गृहेभ्यश्च ददो ग्रामानानेकशः प्रासादं कारयामास गणेशस्य बृहत्तरम् कुण्डिने नगरे तस्मिन् प्राक्तनं संस्थितं लघुं विसर्जयामास सभां प्रविवेश गृहं नृपः आययौ वल्लभस्तत्र श्रुत्वा वार्तां जनेरितां वीरसेनो नरपतिः स्वां सुतां पतिमिच्छति ददौ तस्मै स्वप्नगतं गणेशस्याज्ञया शुभम् दक्षाय राज्ञे महते त्रिलोकश्रुतकीर्तये तस्मात् तस्य भवत्पुत्रो बृहद्भानोरिति श्रुतः ततोऽभवत् खड्गधरः सुलभस्तत् सुतोऽभवत् पद्माकरस्तत्तनयो वपुर्दीप्तस्तु तत्सुतः चित्रसेनस्तत्सुतो भूच्चित्रसेनात्वमेव हि ब्रह्मोवाच विश्वामित्र मुखात् सर्वं श्रुत्वा वंश परम्परां ततः स नरशार्दूलो भीमो नाम महीपतिः सन्तोष्य तं मुनिं प्रार्थ्य पप्रच्च द्विज पुङ्गवं भीम उवाच विनायक कदा मे स्यात् सुप्रसन्ना महामुने तमुपायं वद विभो येन मे तदनुग्रहः कदाहं कृतकृत्यस्य दृष्ट्वा देवं गजाननम् कदाहं कृतकृत्यस्य दृष्ट्वा देवं गजाननम् इति श्रीगणेशपुराणे उपासनाखण्डे परम्परावर्णनं नाम षड्विंशोऽध्यायः।